सर्वेषां कृते सुप्रभातं वदामि। तदनन्तरम् अस्तु, इदानीं कः पठितुम् इच्छति? गणेशमन्त्रं कार्तिक् महोदय आरम्भं करोति वा? ॐ वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। इदमपि पठतु। ॐ सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। रोहित् महोदय पठति वा? अस्तु। गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। इदमपि पठतु। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। धन्यवादः। इदानीं माहेश्वरसूत्राणि अद्य तदेव वयं पठामः, अतः तत्र अस्तु। माहेश्वरसूत्राणि माहेश्वरसूत्राणि इति कथम् आगतं, कुतः आगतं सूत्राणि, कस्मात् आगतं जानन्ति भवन्तः? महेश्वरतः एव। आरो महेश्वरात् आगतं सूत्राणि माहेश्वरसूत्राणि इति। ततः एव वयम् अक्षरमालां वयं न, पाणिनिमहर्षिः रचितवान्, स्वीकृतवान्, तद् कृतवन्तः। परन्तु इदानीम् अक्षरमालां पश्यामः किमिति। अत्र स्वराः अनन्तरं व्यञ्जनानि सन्ति खलु, वयं सर्वे जानीमः एव। परन्तु एकवारं पुनः कथम् इति पश्यामः। स्वराः 13 स्वराः सन्ति, तत्र ह्रस्वाः दीर्घाः इति। कति ह्रस्वाः सन्ति? 5। दीर्घाः 8। आ इ उ ऋ इति ह्रस्वाः सन्ति। दीर्घाः आ इ उ इति भवन्तः जानन्ति एव। ए ऐ ओ औ अपि दीर्घाः। ये इति प्रायः चिन्तयन्ति ह्रस्वः इति, परन्तु तदपि दीर्घाः। अयोगवाहाः इति चतुष्टयम् अस्ति। के इति भवन्तः जानन्ति किम्? अयोगवाहाः जानन्ति वा? उपध्मानीयः किम्? उपध्मानीयः जिह्वामूली। सत्यं। अनुस्वारः विसर्गः जिह्वामूल्यः उद्मा। अनुस्वारः विसर्गः अपि अत्र अस्ति। अनुस्वारः अयोग वाहाः इति तस्य नामकरणम्। अनन्तरं व्यञ्जनानि, कति व्यञ्जनानि सन्ति? अत्र लिखितमस्ति 33। 33 अस्ति, सन्ति। तत्र वर्गीयः अवर्गीयः इति पृथक् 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 अस्ति। वर्गीयः 25, अवर्गीयः 8। अस्तु। के वर्गीयाः के वयं जानीमः एव। कु कु इति कु चु टु तु पु इति अस्ति। कु इत्युक्ते कवर्गः, चु इत्युक्ते चवर्गः, टु इत्युक्ते टवर्गः, तु इत्युक्ते तवर्गः, पु इत्युक्ते पवर्गः। अनन्तरम् अवर्गीयाः मध्ये द्वयं विभज्यं कृतवन्तः। तत्र किम् अस्ति? अन्तस्थाः ऊष्माणः इति। अन्तस्थाः, किमर्थम् अन्तस्थाः इति? यदा वयं वदामः खलु, तत्र अन्ते य इति अस्ति चेत् बहिः न आगच्छति, शब्दः बहिः आगच्छति, परन्तु तत्र वायुः अन्ते एव तिष्ठति, य ज ल व इति। परन्तु ऊष्माणः इत्युक्ते श इति तदा भवति खलु, श श स ह इति, अतः ऊष्माणः।
इदानीं तत्र एतत् बहु मुख्यमस्ति व्यञ्जनानि बहु मुख्यमस्ति अग्रे किमर्थम् इत्युक्ते वयम् अग्रे सन्धि पठामः इदानीं किं किं पठितवन्तः तप्रत्ययस्य कर्मणि कर्तरि भावे अनन्तरं कर्म तव्यत् अन्यर् तद् पठितवन्तः इदानीं सन्धि पठामः गतवर्षे S2 मध्ये वयं सन्धि तत्र पठितवन्तः खलु तत्र सन्धि स्वरसन्धिः अनन्तरं विसर्गसन्धिः पठितवन्तः इदानीं व्यञ्जनसन्धिः पठामः अग्रे अतः एतत् बहु मुख्यमस्ति व्यञ्जनशब्दस्य तदाधारीकृत्य एव अक्षरमाला मध्ये व्यञ्जनम् आधारीकृत्य एव तत्र व्यञ्जनसन्धिः आगच्छति अतः एतत् बहु मुख्यमस्ति मृदुव्यञ्जनानि इति के तत्र तृतीयस्तम्भ तृतीय चतुष्टय पञ्च स्तम्भाः अनन्तरम् अन्तस्थाः यरलव अन्तस्थाः अनन्तरं ह अपि आगच्छति तत्र ह अत्र ऊष्माण मध्ये ह अस्ति खलु तदपि तत्र मृदुव्यञ्जने आगच्छति मृदुव्यञ्जने यदा अहं तत्र सन्धि पाठयामि तर्हि तत्र मृदुव्यञ्जनम् इति वदामि अथवा कर्कशव्यञ्जनम् इति वदामि स्वराः इत्युक्ते भवन्तः जानन्ति सर्वे स्वराः सन्ति परन्तु अत्र तु मृदुव्यञ्जनं बहु मुख्यमस्ति यदा मृदुव्यञ्जनम् इति वदामि तृतीय चतुष्टय पञ्चम स्तम्भाः तत्र सन्ति तत्र के वर्णाः सन्ति तत्र ते एव तत्र आगच्छन्ति अस्तु अनन्तरम् अन्तस्थाः अपि आगच्छति ह किमस्ति एतत् बहु मुख्यमस्ति अतः पुनः पुनः वदामि मृदुव्यञ्जनानि कानि तृतीय स्तम्भे चतुष्टय स्तम्भे पञ्चमस्तम्भे अनन्तरम् अन्तस्थाः ह अस्तु तद् स्मरणे स्थापयन्तु अनन्तरं किम् अस्ति अन्यत् सर्वं कर्कशव्यञ्जनानि इति प्रथम द्वितीय अनन्तरम् ऊष्माणः मध्ये ह नागच्छति यतोहि ह पूर्वं मृदुव्यञ्जनं प्रति आगच्छन्ति इति कारणेन तत्र श स एव अत्र कर्कशव्यञ्जनानि अस्तु मृदुव्यञ्जनानि कर्कशव्यञ्जनानि स्मरणे स्थापयन्तु अथवा कुत्रापि लिखित्वा स्थापयन्तु अस्तु अल्पप्राणाः इत्युक्ते प्रथम तृतीय पञ्चम अनन्तरम् अन्तस्थाः अल्पप्राणाः इत्युक्ते किञ्चिदेव क एव आवश्यकं खलु क ग एव आवश्यकम् प्राणं तदा किञ्चिदेव प्राणः वायुः भवन्तः जानन्ति महाप्राणः अन्यत् सर्वं द्वितीयं चतुष्टयम् ऊष्माणः अपि तत्र महाप्राणाः अनुनासिकाः इदानीं तत्र अनुनासिकाः एतदपि बहु मुख्यमस्ति अनुनासिकाः इत्युक्ते अर्थः कः नासिकद्वारा आगच्छति खलु ञ न न म नासिका तदा स्वीकुर्मः चेत् न आगच्छति एव ङ इति न आगच्छति भवन्तः प्रयत्नं कृत्वा कुर्वन्तु नासिकायाः बहु मुख्यमस्ति ङ शब्दः न आगच्छति बहिः अतः नासिका ङ ञ न म इति नासिका अस्तु एतत् बहु मुख्यमस्ति अस्तु माहेश्वरसूत्राणि व्याकरणस्य आधारभूतानि आधारमस्ति व्याकरणस्य आधारभूतानि सूत्राणि सन्ति कानि एतत् माहेश्वरसूत्राणि इति वदामः तत्र कोऽपि पठितुम् इच्छति माहेश्वरसूत्राणि मोहन महोदय पठ I un ruluk a ong I ouch haya barat lan yamagananam jabhai ghadadash jabagadadash khapa chatatav kapai shashasar hal iti maheshwara sutrani इति माहेश्वरसूत्राणि अत्र अन्तिमवर्णाः सन्ति तत् सर्वम् इत् संज्ञा इति वदामः त्यजामः अस्तु अन्यथा सर्वत्र तद् इदानीम् आ तः
च पर्यन्तं स्वराक्षराणि इति भवन्तः जानन्ति खलु यतोहि अच् शब्दः इति वयं वदामः परन्तु हा इति आरभ्य ल् पर्यन्तं व्यञ्जनानि अस्तु तत्र कथं तत्र समीकृतवन्तः इति पश्यामः अयोन् इति स्थितिः आतः औ पर्यन्तम् अस्ति खलु अ आ इ इति स्वराक्षराणि इदानीं व्यञ्जनानि कानि व्यञ्जनानि कथम् इति चेत् हय वरट् लण् तद् कुत्र गच्छति अत्र गच्छति खलु हय वरट् लण् अनन्तरं ञमङणनं कुत्र ञमङणनं पृथक् अस्ति तद् सर्वं कुत्र गच्छति पञ्चमे पञ्चमस्तम्भे गच्छति अनन्तरं जबञ् गडदश् जबञ् इति अस्ति चेत् कुत्र गच्छति चतुष्टये तदा आगच्छति अनन्तरं तृतीयम् अनन्तरं द्वितीयम् एकं तदा जबगडदश् तृतीयमस्ति जब परन्तु इतः ततः गच्छति जब गडदश् एतत् बहु मुख्यमस्ति तृतीयस्तम्भः बहु मुख्यमस्ति अस्मिन् यदा सन्धि वयम् अद्य पठामः तत्र तृतीयस्तम्भे किम् आगच्छति इति भवन्तः स्मरणे स्थापयन्तु अस्तु अनन्तरं कपचट् कपचटथ कपचटथ कुत्र कपचटथ द्वितीयं चटतौ कपै तत् प्रथमम् अस्तु अनन्तरं किम् अस्ति अन्तिमं शशस हन् हन् इति शशस ह इति अनन्तरं तत्र किम् अस्ति प्रथमम् अन्तस्थाः पञ्चम चतुष्टयं तृतीया द्वितीया प्रथमा अनन्तरम् ऊष्माणः इति तथा कृतवन्तः कवर्गः अथवा कु इति वदामः चवर्गः चु इति शास्त्रे तत्र सूत्राणि मध्ये कु चु टु तु पु इति आगच्छति परन्तु वयं सूत्राणि न पठामः तथापि अनन्तरम् अत्रत्य हाशाशासः खलु इतः आगच्छति किमर्थम् इत्युक्ते ह इति खण्डतः शब्दः आगच्छति क श ष स तदा आगच्छति खलु क च ट तपः इतः दन्तपर्यन्तम् आगच्छति तदा ह श ष स अपि अधः आगच्छति अतः अत्र स्थापितवन्तः अस्तु इदानीं सन्धिः इदानीं कुत्र संशयः अस्ति वा अत्र किमपि संशयः अस्ति वा अग्रे पश्यामः आं वा न वा कोऽपि भ्रमः जायते वा अस्तु शब्दः एव नास्ति किम् इति अस्तु इदानीं सन्धिः सन्धिः नाम किम् अस्ति सन्धिः नाम किम् इति कोऽपि वक्तुं शक्नोति पूर्वं वयं पठितवन्तः स्मरणे अस्ति वा S2 मध्ये कोऽपि वक्तुं शक्नुवन्ति सन्धिः नाम किम् परन्तु सन्धिः नाम कुत्र सन्धि उपयोगं कुर्मः स्वरसन्धि विसर्गसन्धि शब्द सम्बन्धः अस्ति चेत् सम्बन्धः नास्ति शब्दसम्बन्धः एव तत्र वर्ण एतत् सर्वं सम्भवति इदानीं साधारणतया तद् वदामः चेत् सन्धिः उपयुज्य वक्तुं शक्नुमः वा सर्वदा सन्धि सन्धि इत्युक्ते पूर्णरूपेण एव वक्तव्यम् इति अस्ति खलु सर्वं तदा अस्ति खलु पृथक् पृथक् पदं न भवति सन्धि इत्युक्ते पूर्णतया तदा कर्तुं शक्नुमः वा वयं किम् आवश्यकं बहु मुख्यं किम् आवश्यकमस्ति वर्णयोः तत्र किम् आवश्यकम् अतिशयित समीपम् अस्ति बहु अधिक समीपम् अर्धमात्रात् कालात् तद् न्यूनं भवतु तदा एव सन्धिः भवितुम् अर्हति खलु अतिशयित संहिता इति वदामः इत्युक्ते अर्थम् अर्धमात्रा इति अर्थः अर्धमात्रात् कालात् इत्युक्ते अर्थः कः यदा मात्रा इत्युक्ते अ इति वदामः खलु आ इति तदेव अ इति अस्ति चेत् वयं तदा अ इति कुर्मः खलु
परन्तु तत्रापि अर्ध इदानीं इति अस्ति खलु तद् अर्ध भवति तस्मादपि न्यूनं भवति चेत् वयं सन्धि उपयोगं कर्तुं शक्नुमः खलु तदा एव सन्धिः कुत्र उपयोगं कर्तुं शक्नुमः इति वयं पठितवन्तः भगिनी मम हा एक प्रश्नः अस्ति अतिशयित इत्युक्ते सामीप्य खलु सामीप्यं बहु अधिकसामीप्यम् सामीप्य ओके अतिशयिता इत्युक्ते शयिता इत्युक्ते निद्रां न इत्युक्ते तदा बहु ओके अधिकसामीप्यम् आवश्यकमस्ति तत्र सन्धिप्रयोगं कर्तुं शक्नुमः साधारणतया प्रायः सन्धिः विकल्पेन उपयोगं कर्तुं शक्नुमः अस्माकं विवक्षा अनुसारेण एव सन्धिः उपयोगं कर्तुं शक्नुमः यद्यपि स्वरसन्धिः भवतु विसर्गसन्धिः भवतु अथवा अन्यसन्धिः भवतु तत्र सन्धिनिमित्तं तत्र वयं साधारणतया विकल्पेन एव अस्माकं विवक्षा अनुसारेण एव तद् उपयोगं कुर्मः इति अस्ति तद् प्रायः इति किमर्थम् इति वदामि अग्रे वदामि अतः तत्र सन्धिः वर्णविकारः इत्युक्ते वर्णद्वयं तत्र अस्ति तत्र ततः उत्पन्नः किमपि उत्पद्यते खलु केचन स्थाने लोपः भवति केचन स्थाने इतः ततः आगच्छति केचन स्थाने इतः बहिः गच्छति अन्यवर्णः आगच्छति एकं गत्वा अन्यवर्णः आगच्छति अथवा लोपः भवति तद् नियमाः सन्ति तत्र सन्धि निमित्तं तत्र नियमाः सन्ति तद् आधारीकृत्य सन्धिः भवति अस्तु तत्र किं वदामः सन्धिः सर्वदा वर्णद्वयं पश्यामः वर्णद्वयमेव तत्र अन्यपदाः वयं न अन्यपदानि वयं न पश्यामः परन्तु वर्णद्वयमेव तत्र सन्धिः तत्र ततः उत्पन्नं किमपि विकारः अस्ति तदेव सन्धिः इति वदामः अस्तु अत्र संशयः नास्ति खलु अग्रे गच्छामः अस्तु वयं पठितवन्तः स्वरसन्धिः विसर्गसन्धिः अच् इति अपि वयं वदामः खलु यदा स्वरः इति माहेश्वरसूत्राणि मध्ये सन्ति तदा अच् इति वदामः पूर्ववर्णः अनन्तरं परवर्णः तत्र वर्णद्वयमेव वयं तत्र सन्धि मध्ये पश्यामः स्वरः अनन्तरं पूर्ववर्णे अपि स्वरः परवर्णे अपि स्वरः अस्ति चेत् तत्र अच् सन्धिः इति वदामः विसर्गसन्धि मध्ये किं विसर्गसन्धि सर्वदा विसर्गः तदा न तिष्ठति खलु किमपि स्वरः आवश्यकः अस्ति स्वरः विसर्गः अनन्तरं परवर्णे अपि स्वरः भवितुम् अर्हति अथवा व्यञ्जनं भवितुम् अर्हति तत्र विसर्गसन्धिः इति पठितवन्तः इदानीं व्यञ्जनसन्धिः मध्ये किम् अस्ति हल् इति वदामः खलु माहेश्वरसूत्राणितः वदामः चेत् हल् सन्धि मध्ये किं भवति पूर्ववर्णं निश्चयेन व्यञ्जनम् आवश्यकम् परवर्णे स्वरः वा अथवा व्यञ्जनं वा भवतु तर्हि तत्र व्यञ्जनसन्धिः इति वदामः अत्र क्लेशः किमपि नास्ति खलु अग्रे गच्छामः अस्तु इदानीम् अहम् उक्तवती विकल्पेन सन्धिः प्रयोगं कुर्मः इति खलु विकल्पेन साधारणतया विकल्पेन एव सन्धिः केचन स्थाने तत्र वयं नित्यं सन्धिः भवेत् नित्यं सन्धिः निश्चयेन करणीयम् एव इति अस्ति कुत्र इति अस्ति चेत् स्थानत्रये इदानीं प्रथमं किम् इति पश्यामः अत्र किम् अस्ति विद्यालयः इति वदामः खलु वयं विद्यालयः इति वदामः तत्र विद्या आलयः इति एव अस्ति खलु विद्या आलयः विद्यालयः आलयः इत्युक्ते भवनम् इति वक्तुं शक्नुमः विद्या कुत्र अस्ति तद् विद्यालयः विद्या यदा पाठयति अथवा तदा विद्या आलयः इति लेखितुं शक्नुमः वा वयं न तत्र विद्यालयः इति एव उपयोगं कर्तुं शक्नुमः किमर्थं विद्यालयः विद्या आलयः
विद्या आलयः अत्र किम् अस्ति स्वरसन्धिः अस्ति खलु सवर्णदीर्घः सन्धिः इति विद्यालयः इति वदामः खलु आ इति अस्ति वर्णद्वयम् अतः विद्यालयः इति स्वरसन्धिः परन्तु किमर्थं वयं विद्यालयः इति विद्या आलयः इति न लेखितुं शक्नुमः किमर्थम् इत्युक्ते एतत् अस्ति समासः इति भवन्तः अग्रे पठन्ति परन्तु इदानीं वदामि अग्रे इत्युक्ते जनवरी मास अनन्तरं पठन्ति भवन्तः द्वितीय एतत् मध्ये अस्तु समासः समासः इत्युक्ते कः अर्थः द्वयोः पदयोः एकपदी भवनम् समासः इत्युक्ते द्वयोः पदयोः इदानीं पदद्वयम् अस्ति खलु विद्या इति एकं पदम् आलयः इति एकं पदम् पदम् इत्युक्ते कति पदानि सन्ति साधारणतया वक्तुं शक्नोति धातु क्रियापदं नामपदं नामपदम् उत्तमं क्रियापदं नामपदं पदद्वयमेव अतः तत्र समासे इदानीं सन्धि मध्ये वर्णद्वयं पश्यामः समासे पदद्वयं पश्यामः अस्तु पदद्वयम् अतः द्वयोः पदयोः एकपदी भवनम् इत्युक्ते एकपदमेव सम्भवति पदद्वयं विद्या इति पद एकं पदम् आलयः इति एकं पदं तद् योजयामः चेत् विद्यालयः इति एकपदम् अत्र सम्भवति तत्र समासः इति वयं वदामः तत्र सन्धिः नित्यं भवति नित्यं सन्धिः आवश्यकम् अस्ति अस्तु इतोपि एकम् उदाहरणं पीताम्बरः पीताम्बरः कः अस्ति पीताम्बरः इति कः कं वयं वदामः तद् विष्णुः अथवा हरिः विष्णुः पीताम्बरः पीता अम्बरः इति वक्तुं शक्नुमः वा पीता अम्बरः इति वक्तुं शक्नुमः वा न पीताम्बरः इति एव वदामः किमर्थम् इत्युक्ते अत्र समासः अस्ति इति कारणेन पीताम्बरः संशयः नास्ति खलु अग्रे गच्छामः सन्धि कुत्र भवति इदानीं प्रथममस्ति समासे अस्तु इदानीम् अन्यत् सन्धिः अन्यत् कुत्र भवति इदानीं पिता किं करोति एकः पिता अस्ति सः किं करोति पिता अर्चति सः अर्चनं करोति खलु गणेशस्य अतः पिता अर्चति इति वदामः पुत्रः पश्यति ओ पिता करोति अहमपि करोमि इति सः चिन्तयति सः अपि करोति समानं पुत्रः अन्वर्चति अस्तु पुत्रः अन्वर्चति पिता यत् करोति समानं पुत्रः करोति अन्वर्चति अत्र अनु अर्चति इति अस्ति खलु अनु इति किम् अस्ति इति भवन्तः जानन्ति वा उपसर्गः उत्तमम् उपसर्गः अस्ति उपसर्गः अनु अर्चति यत्र उपसर्गः अस्ति तत्र वयं सन्धिः उपयोगं नित्यं करणीयम् एव अनु अर्चति इति वक्तुं न शक्नुमः पुत्रः अनु अर्चति इति वक्तुं न शक्नुमः अन्वर्चति इति एव वदामः अस्तु तत्र उपसर्ग धातु उपसर्गयोः अत्रापि समासः अस्ति धातूपसर्गयोः अत्र समासः अस्ति अतः एव तथा अस्ति धातुः उपसर्गः द्वयं योः इति भवन्तः जानन्ति खलु सप्तमी मध्ये आगच्छति इति धातु उपसर्गयोः सन्धिः नित्यं भवति भवन्तः अहं चिन्तयामि विकसति इति अस्ति खलु यदा तत्र सन्धिः लङ् लकारे पठितवन्तः प्रायः भवन्तः पश्यन्तु तदा तत्रापि धातु उपसर्गयोः तत्र भवति धातु उपसर्गयोः निश्चयेन सन्धि भवति इदानीं कुत्र कुत्र सन्धिः भवति इति पठितवन्तः समासे धातु उपसर्गयोः सन्धिः नित्यम् अस्तु अग्रे इदानीम् इतोपि एकमस्ति एकपदे इति किम् अस्ति एकपदे नदी अस्ति खलु नदीद्वयम् अस्ति तत्र वयं किं विभक्ति मध्ये कथं वदामः नद्यौ इति वदामः खलु
नदी औ इति उपयोगं कर्तुं न शक्नुमः नद्यौ एकपदे एव तद् नद्यौ इत्युक्ते एकपदम् अस्ति खलु इदानीं नामपदम् इति भवन्तः रोहित् महोदय उक्तवान् सम्यक् नामपदे तत्र विभक्तिरूपं वयं कुर्मः तत्र द्वितीय विभक्ति मध्ये तत्र नद्यौ इति द्विवचने क्षम्यतां द्विवचने प्रथमा विभक्ति द्विवचने नद्यौ इति वदामः तदपि पदमेव खलु तद् पदम् अस्ति तद् पदम् एकपदे तद् नद्यौ इति एव वक्तव्यम् इदानीं कपिः अस्ति खलु तत्र नदी इति ईकारान्त कपि पश्यामः कप्यौ वर्णः पिङ्गलः क्षम्यतां कप्योः वर्णः पिङ्गलः कप्योः इति कपियोः वर्णः पिङ्गलः इति वक्तुं शक्नुमः वा वयं न कप्योः वर्णः पिङ्गलः इति एव तत्र वक्तुं शक्नुमः तर्हि कुत्र कुत्र सन्धि भवति सन्धि नित्यं भवति भवन्तः किं किं पठितवन्तः मासे उपसर्गयोः मासे धातु एकपदे अनन्तरम् एकपदे तद् नित्यं करणीयम् एव सन्धिः अस्तु भगिनी तत्र किमस्ति संहिता सन्धि भेदकः कपि इ प्लस् ओ संहिता संज्ञा अस्ति सन्धि समानं संहिता इत्युक्ते समीपे संहिता इत्युक्ते बहु समीपे अस्ति इति सन्धि एव अस्तु धन्यवादः अत्र वयं स्वरसन्धि पठितवन्तः अच् सवर्णदीर्घ गुणसन्धि वृद्धिसन्धि यण् सन्धि पूर्वरूप यान्तवान्तादेशः सन्धि इति पठितवन्तः अनन्तरं विसर्गसन्धि मध्ये किं किम् उत्वं लोपः रेफः सकारः इति अपि पठितवन्तः अस्तु इदानीं व्यञ्जनसन्धिः इति व्यञ्जनसन्धिः कः पठितुम् इच्छति कोऽपि पठति वा दिवाकर महोदय पठतु स्वर व्यञ्जनवर्णयोः परयोः पूर्वस्मिन् व्यञ्जनवर्णे यः विकारः भवति सः व्यञ्जनसन्धिः इति कथ्यते स्वरव्यञ्जनवर्णयोः परयोः स्वरव्यञ्जनवर्णयोः परयोः पूर्वस्मिन् व्यञ्जनवर्णे यः विकारः भवति पूर्वस्मिन् व्यञ्जने यत्र विकारः भवति तत्र वयं सन्धिः व्यञ्जनसन्धिः इति वदामः किम् इति अग्रे पश्यामः अस्तु इदानीं व्यञ्जनसन्धि किं किं पठामः इतोपि अधिकाः सन्ति परन्तु अस्मिन् चक्रे एतदेव पठामः जस्त्वसन्धिः चर्त्वसन्धिः अनुस्वारसन्धिः परसवर्णसन्धिः च्छुत्वसन्धिः ष्टुत्वसन्धिः अनुनासिकसन्धिः छत्वसन्धिः इति अष्टसन्धयः वयं पठामः अस्तु अस्मिन् चक्रे जष्ट्वसन्धिः जष्ट्व इति वदामः खलु कः अर्थः जातः जबगडदश् इति अधः श इति आगच्छति श इति लोपः भवति खलु इति संज्ञा जबगडदश् अत्र तृतीयम् अहम् उक्तवती खलु तृतीयं स्मरणे स्थापयन्तु इति अतः जबगडदश् अतः एव जष्ट्वसन्धिः इति वदामः जष्ट्वसन्धिः इदानीं पठामः अस्तु एकैकं पठति वा अथवा त्रयं मधु भगिनी आरम्भं करोतु उत्तमाः जनाः सूर्योदयात् प्रागेव उत्तिष्ठन्ति प्रागेव इति अस्ति प्राक् एव इति प्रागेव अस्तु अग्रे पठतु भगिनि जगद्गुरुः अस्मान् पातु
जगद्गुरु अस्मान् पातु जगद्गुरुः इति जगद्गुरुः इति अनुपदम् तृतीयमपि तेन महद्यशः सम्पादितम् तेन महद्यशः सम्पादितं महत् यशः महद्यशः इति अनुपदम् अस्तु इदानीं जेम्स् महोदय पठति वा सम्यग् अभिहितं भवत्या सम्यक् अभिहितं सम्यक् विहितम् स्वरान्ताः व्याकरणे अजन्ताः इति उच्यन्ते स्वरान्ताः व्याकरणे अजन्ताः अच् अन्ते अन्तः अच् अन्तः अशोकः सम्राट् इति उपाधिना ख्यातः आसीत् ख्यातः आसीत् सम्राट् इति सम्राट् इति अग्रे कः पठितुम् इच्छति केशव महोदय पठतु षडाननः शिवस्य पुत्रः षड् आनः इति वदामः परन्तु प्रातिपदिकं षष् अस्ति षष् इति प्रातिपदिकं षष् आनः षडानः बालः षडपि कदलीफलानि खादितवान् षड् अपि किमर्थम् अत्र षट् अपि तत्र परिवर्तनं करणीयम् आसीत् अस्तु इदानीं एतत् कः पठितुम् इच्छति मोहन महोदय पठति वा कुत्र तत्र इदानीं नियमाः पठामः प्रथमनियमः पदान्ते विद्यमानानाम् 1 2 3 4 वर्णानां स्वरे परे ततद्वर्गीय तृतीय व्यञ्जनम् आदेशः भवति एतत् पठित्वा भ्रमः जायते खलु किम् इति अस्तु पश्यामः किमस्ति अत्र 1 2 द्वितीयं तृतीयं चतुष्टयस्तम्भाः सन्ति तत्र पूर्वम् अस्ति अनन्तरं किम् अस्ति परवर्णे स्वरः अस्ति कचटतप एतत् मध्ये पञ्चमः नास्ति पञ्चमस्तम्भः नास्ति 1 द्वितीयं तृतीयं चतुष्टयं कोऽपि वर्णः अस्ति ततः कोऽपि वर्णः अस्ति अनन्तरं स्वरवर्णः अस्ति तर्हि अत्रत्य पूर्ववर्णस्य परिवर्तनं भवति तृतीयमध्ये परिवर्तनं भवति अस्तु अनन्तरं स्वरः तथा एव तिष्ठति अवगतं वा अत्र अस्ति खलु 1 2 3 4 प्लस् स्वरः तथा तृतीयमध्ये एकं तृतीयस्तम्भमध्ये किम् अस्ति तद् परिवर्तनं भवति स्वरः तथा एव तिष्ठति अवगतं तद् तत्र माहेश्वरसूत्राणि जै इति वक्तुं शक्नुमः जै जतः कपयत पर्यन्तं जै एते सर्वाणि तत्र तत् प्रत्याहारः इति वदामः तत् प्रत्याहारः जै तदेव प्रत्याहारः प्रत्ययः भिन्नः प्रत्याहारः भिन्नः प्रत्ययः इत्युक्ते किं तत्र एकं तद् नियमः अस्ति खलु तद् एव उपयोगं करणीयम् इदानीं रामः इति शब्दस्य राम इति प्रातिपदिकं सु इति प्रत्ययस्य योजनेन रामः कथम् इति न मा पृच्छन्तु तत्र प्रक्रिया सन्ति सु इति प्रत्ययः योजयामः चेत् तत्र रामः इति प्राप्नुमः परन्तु प्रत्याहारः इति किम् अस्ति इत्युक्ते माहेश्वरसूत्राणि मध्ये इदानीं हल् इति प्रत्याहारः अच् इति प्रत्याहारः तथा अस्ति सर्वत्र प्रत्याहारः वक्तुं शक्नुमः निश्चयेन जै जै अस्तु धन्यवादः तत्र इदानीम् एकम् उदाहरणं पश्यामः प्राक् एव इति तत्र पठितवन्तः खलु प्रथम तत्र दृष्टवन्तः प्राक् एव प्रागेव इति कथं साध्यम् इति पश्यामः क अनन्तरं ये एव वर्णद्वयम् आवश्यकं सन्ति करणीयं चेत् तर्हि तत्र क इति प्रा एव इति क ए इति स्वीकुर्मः
स्वरः अस्ति खलु ए इति। अनन्तरं किं भवति क इति कस्मिन् कु वर्गे अस्ति खलु का ख ख ग क ङ मध्ये क इति अस्ति कवर्गः कवर्गः। तत्र तृतीयस्तम्भे किम् अस्ति समानं किम् अस्ति ग अस्ति खलु ग अस्ति प्राग् एव अतः तत्र परिवर्तनं जातं पदान्ते। अत्र पदस्य अन्ते काकारस्य स्थाने गकारः आदेशः भवति। आदेशः इत्युक्ते अर्थः कः एकं गच्छति द्वितीयम् आगच्छति खलु गकारः आदेशः भवति। तत्र वयं प्राग् एव इति अपि लेखितुं शक्नुमः प्रागेव इति अपि लेखितुं शक्नुमः द्वयमपि लेखितुं शक्नुमः। समासे अस्ति चेत् एकपदं तत्र भिन्नं कर्तुं न शक्नुमः परन्तु अत्र तु प्राग् एव इति द्वयमपि लेखितुं शक्नुमः परन्तु प्राक् इति न करणीयं प्रागेव तदपि अस्माकं विकल्पः अस्ति विवक्षा अस्ति अस्माकं विवक्षा अनुसारेण प्राक् एव इति अपि लेखितुं शक्नुमः यदा कुत्रापि प्रयोगे अथवा वयं चिन्तयामः न एकम् एव पदे स्थापयामः इति अस्ति चेत् प्रागेव अथवा प्रागेव इति द्वयमपि उपयोगं कर्तुं शक्नुमः। परन्तु प्राग् एव समासः अस्ति नास्ति नास्ति समासः नास्ति प्रागेव इति प्राग् धातुः अस्ति किं प्राग् प्लस् ए धातु नास्ति प्राक् इति वर्णः क वर्णः ए वर्णः द्वयं वर्णः एव द्रष्टव्यं सन्धिमध्ये समासमध्ये पदं द्रष्टव्यमस्ति सन्धिमध्ये वर्णः एव द्रष्टव्यम् अस्तु प्राग् एव इति अत्र संशयः नास्ति खलु अग्रे गच्छामः एतत् बहु मुख्यमस्ति अतः पृच्छामि पुनः जस्त्वसन्धिः बहु मुख्यमस्ति। इतोपि एकं पश्यामः तत् अपि भवन्तः सर्वदा वदन्ति तत् अपि कर्तुं शक्नोमि इति वयं वदामः खलु तत् अपि वक्तुं शक्नुमः अथवा तदपि तद् कथम् आगच्छति तदपि इति तत्र त इति अस्ति स्थाने तकारस्य स्थाने तृतीयं किम् अस्ति तद अस्ति खलु तदा दा अस्ति तद् परिवर्तनं भवति तदपि पदान्तस्य तकारस्य स्थाने दकारः आदेशः भवति अस्तु तत्रापि तदपि इति उपयोगं लेखितुं शक्नुमः अथवा तद् अपि इति अपि लेखितुं शक्नुमः अस्तु अथवा तत् अपि लेखितुं शक्नुमः वयं वदामः वयं सन्धि न कुर्मः इति अस्ति चेत् तत् अपि यदा सन्धि कुर्मः इति वयं चिन्ता विवक्षा अस्ति तद् वयं पश्यामः चेत् तदपि अथवा तद् अपि इति हलन्तरूपेण अपि लेखितुं शक्नुमः अस्तु परन्तु तद् अपि तदपि अतः तत्र किमस्ति तत्र प्रथम एतत् स्मरणे अस्ति वा किम् इति किं वदामि प्रथम एतत् किं नियमः कः इति वक्तुं शक्नोति भवन्तः कोऽपि वदति वा प्रयत्नं करोति वा वर्गीयव्यञ्जनस्य तृतीय अक्षरः व्यञ्जन आदेशः तद्वर्गीयस्य तृतीयव्यञ्जनम् आदेशः भवति पदान्ते पदस्य अन्ते पदान्ते विद्यमानानाम् एकं द्वितीयं तृतीयं चतुष्टयं वर्णानां सम्भस्य वर्णानां स्वरे परे तद्वर्गीयस्य समानवर्गीयस्य इदानीं त इति तत् इति अस्ति अनन्तरं स्वरः अस्ति अपि इदानीं तग् अपि इति कर्तुं शक्नुमः वा अथवा तज् इति कर्तुं शक्नुमः न समान तत्र एव ध मध्ये तस्मिन्नेव तृतीयव्यञ्जनम् आदेशः भवति अस्तु प्रथम इदानीं द्वितीयं पश्यामः द्वितीयं किम् अस्ति मृदुव्यञ्जने परे
पूर्वं स्वरव्यञ्जने परे इति मृदुव्यञ्जने के कानि व्यञ्जन अक्षराणि सन्ति मृदुव्यञ्जने वक्तुं शक्नुमः तृतीय चतुर्थः तृतीय तृतीया मृदुव्यञ्जने चतुर्थ मृदु पंच तृतीय चतुर्थ तृतीय तृतीय पंचमः चतुर्थ पञ्च हम्म, अनन्तरं अनन्तरं अन्तस्थाः ह। ह उत्तमं महोदय तदस्ति मृदुव्यञ्जनम् अतः एव पूर्वमेव उक्तवती तत्र मृदुव्यञ्जनम् आगच्छति चेत् समानमेव भवति तत्र तृतीयमध्ये परिवर्तनं भवति प्रथम द्वितीय तृतीय चतुर्थ स्तम्भे पूर्ववर्णे अनन्तरं मृदुव्यञ्जने तृतीय चतुष्टय पञ्च ह्यरलवः तत्र तृतीयवर्णं प्रति परिवर्तनं भवति मृदुव्यञ्जने पूर्वं स्वरव्यञ्जने इदानीं मृदुव्यञ्जने द्वितीय सोपानम् अथवा नियमः जगत् गुरुः इति वदामः चेत् किं जगत् जगत् ग इति तत्र मृदुव्यञ्जनमस्ति खलु ग इति मृदुव्यञ्जनमस्ति तत्र जगत् इति तकारस्य तत्र तृतीय सोपाने किम् अस्ति दकारः अस्ति अतः जगद्गुरुः जगद्गुरुः तदा समानमस्ति भगवद्गीता खलु भगवद्गीता इति वदामः भगवत् गीता अत्र भगवद्गीता इति आगतं तदा समानमेव जगद्गुरुः ग इति इतोपि एकं पश्यामः चेत् अप् जम् अप् जम् अप् इत्युक्ते अर्थः कः अपवर्गः अप् इत्युक्ते अर्थः जलं जलस्य अन्य पर्यायपदमस्ति अप् अस्तु अब्जम् अप् जम् इत्युक्ते तत्र पा इति अस्ति खलु प तत्र ज इति तृतीयस्तम्भे अस्ति मृदुव्यञ्जनमस्ति ज अतः तत्र प ब मध्ये परिवर्तनं भवति अब्जम् पकारस्य स्थाने बकारः आदेशः अब्जम् अब्जम् इत्युक्ते अर्थः कः जानन्ति वा तिमिः लोटस् कमलपुष्प अस्ति खलु कमलपुष्प लोटस् तद् अब्जम् इति वदामः खलु अस्तु अनन्तरं भगिनी इतोपि अत्र अधिकं विकल्प नास्ति किम् विकल्पः नास्ति अब्जम् इति जगद्गुरु एव समासः अस्ति समासः समासः जगद्गुरु अपि समासः अस्तु धन्यवादः बुद्धिः बुद्धिः इति वयं वदामः खलु बुद्धिः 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 अस्ति वा इति तत्र बुद्ध द इति कुत्र अस्ति चतुर्थस्तम्भे अस्ति तत्र धि तत्रापि तदपि किम् अस्ति चतुर्थस्तम्भे एव अस्ति खलु बुद्ध द्विवारं तत्र द मध्ये परिवर्तनं भवति बुद्ध बुद्धिः अत्र किम् अत्र क्लेशः अस्ति परिवर्तनं करणीयं धकारस्य स्थाने दकारः आदेशः भवति अतः बुद्धिः बुद्धिः इति एकपदमस्ति अस्तु अस्तु इदानीम् इतोपि एकं पश्यामः कोऽपि पठितुम् इच्छन्ति कार्तिक् महोदय पठतु द्वयं पठतु दिक् अम्बरः दिक् अम्बरः दिगम्बरः उत्तमं दिगम्बरः ग इति आगच्छति तत् प्लस् एव तदैव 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 न तदेव तदैव तद् ए अस्ति खलु ऐ न आगच्छति ऐ कुत्र आगच्छति गुणसन्धि मध्ये आगच्छति आ इति आवश्यकं खलु प्रथम मध्ये आ अनन्तरम् ए इति ऐ इति आगच्छति परन्तु अत्र त इति त इति व्यञ्जनमस्ति तदेव उत्तमं हेमन्त महोदय प्रयत्नं करोति आं भगिनि अच् वर्णः अज् वर्ण अज् वर्णः च इति स्थाने च इति अस्ति खलु तत्र कुत्र अस्ति च तत्र तृतीयस्तम्भे किमस्ति ज
अज् वर्णः इति। उत्तमम्। अपजातम् अब्जातम् अब्जातम्। अनन्तरं वदेत् इति अदपि पठतु महोदय, हेमन्त महोदय। वदेत् इति वदेत् इति इति अस्ति तर्हि आम् अधेति अधेति वा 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 वदेत् वदेति सारी वदेति वदेदिति वदेति त इति अस्ति खलु तवर्गः, तवर्गस्य तृतीयं द इति परिवर्तनम् आवश्यकं, तर्हि तत्र वदेद् इति। अस्तु, इदानीं रोहित महोदय पठति वा? उत् योज गच्छति। उत् गच्छति। उद्गच्छति। उद्गच्छति इति उत्। बुभृत् आगतः। बुभृद् आगता आगतः। बुभृद् आगतः। अग्रे दिवाकर महोदय पठति वा? इदानीम् एकपदम् अस्ति तद् पृथक् पृथक् करणीयम् अस्ति। पृथक् पृथक् बालः, पृथक् बालः, बालाः, पृथक् बालाः, पृथक् बालाः, बालः। ग इति अस्ति खलु, ग कुत्र वयं तदा पश्यामः चेत् तत्र द्वयम् इति स्थाने भवति खलु, तदा अस्ति चेत् वयं तत्र सन्धिः कृतवन्तः प्रायः इति कृत्वा वयम् अवगन्तुं शक्नुमः। पृथक् बालः क इति आवश्यकं, ग स्थाने क आवश्यकम् अस्ति। उत्तमम्। अब्धिः अब्धिः दिः उत्तमम्। अब्धिः इति अब्धिः आगतम्। अस्तु, केशव महोदय प्रयत्नं करोति वा? स्यादात्मवृत्तः स्यात् ता इति नास्ति चेत्, ता इति वदामः चेत् आकारम् आगच्छति खलु। स्यात् आत्मवृत्तः। स्यात् आत्मवृत्तः। वृत् आत्मवृत्। जगद्गुरुः जगत् गुरुः जगत् इति न वदतु महोदय, जगत् तदा जगत् गुरुः। अस्तु, इदानीं कार्तिक महोदय प्रयत्नं करोति। भगिनी, भगवत् प्लस् इच्छा, भगवद् इच्छा। भगवत् इच्छा। अच् प्लस् वर्णः अज् वर्णः। अच् वर्णः। मोहन महोदय। मोहन महोदय। सम्राट् इच्छा। सम्राट् इच्छा। सम्राट् इति अत्र ड तृतीयमस्ति अस्ति, अतः प्रथम सम्राट् इच्छा। सुबन्तः सुप् अन्तः। उत्तमं। सुबन्धः सुबन्धः वयं सर्वदा शृणुमः, इतः एव तदागतं सुबन्धः अजन्तः सर्वम्। अस्तु, जस्ट् सन्धिनिमित्तम्। अस्तु, इदानीं भवन्तः तत् पश्यन्ति चेत् झटिति मनसि आगच्छति खलु, जस्त्वमेव इति। एकः प्रश्नः भगिनी, तत्र सम्राट् इच्छा सम्यक् भवति, सम्राड् इच्छा न भवति इत्युक्ते तत् पदं नास्ति। अहं जानीमः खलु, पूर्वे जानीमः। We need to know that सम्राट् सम्राट् इच्छा। सत्यं सत्यं। पूर्वं यतोहि सम्राट् इच्छा इति किमपि नास्ति खलु, सम्राट् इच्छा किमस्ति तत्र। अतः वयं तदा यदा भवन्तः कुत्रापि कथां वा अथवा सूत्राणि वा अथवा पद्यानि वा अथवा किमपि तत्र पश्यन्ति संस्कृते, तद् सर्वदा तत्र विभज्य वयं किमर्थं विभज्य कुर्मः, किमर्थम् इत्युक्ते अवगमनार्थं, किम् इति अवगमनार्थं वयं विभज्य तद् कुर्मः। श्लोकाः पठन्ति खलु,
श्लोकान् पठन्ति तत्र श्लोकाः मध्ये किमस्ति तदपि तद् पश्यामः अवगन्तुं शक्नुमः। अस्तु, इदानीं द्वयं पठितवन्तः। परवर्णे स्वरः वा मृदुव्यञ्जनः वा भवतु, प्रथम द्वितीय तृतीय चतुष्टये स्तम्भे किम् अस्ति तद् तृतीयस्तम्भे तद्वर्गीयस्य परिवर्तनं भवति, आदेशः भवति इति। इदानीम् इतोपि एकम् अस्ति, द्वयं पठितवन्तः। इदानीं तृतीयमस्ति पदान्ते विद्यमानस्य षकारस्य स्वरे व्यञ्जने वा परे डकारादेशः भवति। षकारः अस्ति चेत् डकारः भवति। किमर्थं? षकारः अस्ति चेत् डकारः भवति। तत्र एकम् अस्ति खलु ऋटु रसाणां मूर्धाः, ऋटु रसाणां मूर्धाः इति मूर्धाः मूर्धस्थाने अस्ति। भवन्तः गत S2 मध्ये पठितवन्तः प्रायः सूत्राणि। तत्र कुत्र स्वरः अस्ति इति श इति अस्ति खलु, अत्र श ऊष्माणः, तत्र श सा इति आगच्छति खलु, वयं दृष्टवन्तः। श इति अन्यत्र सर्वत्र तद् लोपः भवति, श एव परिवर्तनं भवति। श इति टकारस्थाने अस्ति इति कारणेन टकारः इति टवर्गे इति अस्ति। अत्र तृतीयमध्ये डा इति आगच्छति खलु, श एव तत्र भवति, षकारस्य एव भवति। अन्य सर्वः श सा सर्वं लोपः भवति। अतः तद् विषये वयं न चर्चयामः। षकारस्य डकारपरिवर्तने भवति। षकारः पूर्वपदमस्ति, स्वरः वा मृदुव्यञ्जनं वा भवतु परवर्णे, तर्हि डकार आदेशः भवति। अस्तु, इदानीं षष् इति वदामः चेत् षड् इति आगच्छति खलु। वयं पूर्वं षड्वादनं षडाननः इति ड इति मध्ये कथम् आगच्छन्ति इति। षष् प्लस् आननः षडाननः। षष् किम् अस्ति, पठति वा बालमहोदय? पठतु। आं भगिनि, षष् दुर्गाणि, अत्र षड् दुर्गाणि, षष् इति अस्ति, षड् दुर्गाणि। षष् रसाः, षड्रसाः, षड्रसाः। अनन्तरम् इतोपि षड्वादनं। किमर्थम् इत्युक्ते तत् सर्वं मृदुव्यञ्जने अस्ति खलु। तत्र आ इति स्वरः द इति मृदुव्यञ्जने अस्ति, र इति अपि मृदुव्यञ्जने अस्ति, व अपि मृदुव्यञ्जने अस्ति। अतः तत्सर्वं तत्र ड मध्ये परिवर्तनं जातं। जस्ट् सन्धिः उपयोगं करणीयम्। अस्तु, इदानीम् अभ्यासं पश्यामः। अभ्यासः भगिनी, अस्तु, तत्र स लोपः भवति। श एव तद् षकारे षकारस्य एव वयं मुख्यमध्ये इदानीं हा इति अस्ति, हा अनन्तरं ग इति आगच्छति चेत् तत् भिन्नप्रक्रिया, तद् वयं न पश्यामः। भिन्नप्रक्रिया एव। तद् भिन्नप्रक्रिया, लोपः किमपि भवति, तद् वयं न पठामः अस्मिन् स्तरे। तद् व्याकरणम् अधिकं पठामः, तत्र भवति, सूत्राणाम् अस्ति तत्र स्थितिः। अतः षकारस्य एव इदानीं पश्यन्तु। अस्तु, इदानीं वक्तुं शक्नुमः। हेमन्त महोदय प्रयत्नं करोति वा? अभ्यासं करोतु। प्रथमम् अहं वदामि, द्वितीयतः भवान् आरम्भं करोतु। तत् अस्माकं, त अस्ति आ, त एव वयं पश्यामः। त इति किम् अस्ति, प्रथम स्तम्भे अस्ति, अतः तृतीयमध्ये स्वरः अस्ति, अतः तृतीयमध्ये परिवर्तनं जातं, तदस्माकम् इति। तद् अस्माकं, तदस्माकम् इति आगतम्। अस्तु, तत् अस्माकम् इति लेखितुं शक्नुमः।
अस्माकं विवक्षानुसारेण तदस्माकम् इति अपि लेखितुं शक्नुमः। विवक्षा इत्युक्ते वक्तुम् इच्छा, विवक्षा इति अस्ति। अस्तु, तर्हि तदस्माकम् इति वक्तुं शक्नुमः। अस्तु, इदानीं प्रयत्नं करोतु हेमन्त महोदय। वाक् वाक् ईशः क अद्य ई वागीश वागीश वागीशः ग क इति स्थाने तत्र ग मध्ये परिवर्तनं भवति वागीशः। एतत् अस्ति खलु, भवन्तः सर्वदा यदा सन्धि पठन्तः सन्ति तत्र एतत् लिखित्वा स्थापयन्तु अथवा प्रिण्ट् औट् कृत्वा स्थापयन्तु। एतत् स्तम्भः तत् सर्वम् 1 2 3 इति स्थापयन्तु। तर्हि झटिति तद् दृष्ट्वा कर्तुं शक्नुमः वयं यदा पठन्तः सन्ति तत्र। अस्तु महोदय, वाक् व्यवहारः हेमन्त क अधिकः व्य व वाग्विहारः वाग्व्यवहारः वाग्व्यवहारः। अस्तु, वेदान्त महोदय पठति वा? मधु लिट् अस्ति। ट अधिक आ मधु लिड् अस्ति। मधुलिड् अस्ति। मधुलिट् इत्युक्ते अर्थः कः जानन्ति? न। भ्रमरः अस्ति। भ्रमरः अस्ति खलु, भ्रमरः, तदा मधुलिड् अस्ति। उत्तमम्। द्वितीयमपि पठतु महोदय, वेदान्त महोदय। मधुलिट् डयते। मधुलिट् डयते। मधुलिड् डयते, ड इति ट अस्ति। इदानीम् अत्र किम् आसीत्? मधुलिट् अस्ति इति पृथक् पृथक्। इदानीं विच्छेदनं कुर्मः, पदविच्छेदनं कुर्मः। मधुलिट् डयते, ड अस्ति खलु, अत्र एव सन्धिः इति ड मध्ये सन्धिः अस्ति। ट इति परिवर्तनं करणीयमस्ति। ड मधुलिट् डयते। अस्तु, अग्रे कस्य पर्यायः? केशव महोदय न, क्षम्यतां, मधु भगिनी पठतु। सम्यगुभयोः। इदानीम् एकनिमिषं। सम्यगुभयोः इत्युक्ते तत्र पदमेकमेव लिखितमस्ति। कुत्र सन्धिः इति कथं अवगन्तुं शक्नुमः वयं? संज्ञा मध्ये आगच्छति वा, गु मध्ये आगच्छति वा? संज्ञा इति किम्? सम् इति सम् युगुभयोः इति किमपि न श्रुतवन्तः, अतः संज्ञा इति नास्ति। गु इति अस्ति चेत् तत्र भवितुम् अर्हति। सम्यक् उभयोः। उत्तमं, सम्यक् उभयोः। उ इति स्वरः, अन्यत् सर्वं व्यञ्जनम्। षड्दर्शनानि। षष् प्लस् दर्शनानि, षड्दर्शनानि। उत्तमं, षष् इति आगच्छति। षष् दर्शनानि, षड् दर्शनानि। अन्तिमम् अपि पठतु भगिनि। द्विङ् भयम्। So द्विड् भयम्। So द्विड् भयम्। So द्विट् टकार किमस्ति? टकारः अस्ति। अस्ति, तद् डकारः अस्ति खलु, तत्र द्विष् भयम् इति। द्विष् इत्युक्ते शत्रु इति, शत्रुता इति वक्तुं शक्नुमः। द्विष् भयम्। अस्तु, इदानीम् इतोपि एकं, तत्र वयं त्रयमपि पठितवन्तः खलु मृदु तत्र। इदानीं सर्वदा तत्र पदान्ते विद्यमानं 1 2 3 4 वर्णानां तद्दद्वर्गीय तृतीयव्यञ्जनम् आदेशः भवति, संहिता नास्ति चेदपि। अस्तु, संहिता नास्ति चेदपि तद् भवितुम् अर्हति, द्वयमपि। इदानीं
वाक् इति लिट् तत् अनुष्टुब् भगवत् अच् सम्राट् शश् इति अस्ति तद् कवर्गः अस्ति ग वाग् इति वदामः लिड् इति वदामः तदपि कर्तुं शक्नुमः संहिता नास्ति चेदपि पदम् अस्ति चेदपि द्वयमपि सम्यक् एव वाक् अपि सम्यक् वाग् अपि सम्यक् लिट् अपि सम्यक् लिड् अपि सम्यक् तत् अपि सम्यक् तदपि सम्यक् अनुष्टुब् भगवद् भगवद् अच् अज् सम्राट् सम्राड् शश् षड् इति वयं वक्तुं शक्नुमः एतत्तु विकल्पेन भवन्तः किम् इच्छन्ति इदानीं तद् अपि इति वयं वक्तुम् इच्छति चेत् तद् अपि इति वक्तुं शक्नुमः अथवा तत् अपि इति कुर्मः चेत् तत् अपि इति पदं परन्तु तत्र संहिता अन्यपदं नास्ति चेदपि तत् अथवा तद् इति तत्र निश्चयेन तद् स्थातुं शक्नोति अस्तु तदेव प्रथम एतत्तु मुख्यमस्ति सर्वदा यथा सन्धि प्रयोगं कुर्मः प्रथमं जश्चो सन्धि करणीयम् एव जश्चो सन्धि कृत्वा एव अनन्तरं के सन्धयः सन्ति तत्सर्वम् उपयोगं कर्तुं शक्नुमः अहं रोहित् महोदय तदर्थम् अहं like an elder person सम्यक् न वदति सम्यक् वदति तदा अहं किमर्थं सम्यक् इति वदति इति दोषेण वदति प्रायः इति खलु सत्यम् अहं कथमस्ति भवान् अहं सम्यक् अस्मि इति वदन्ति किमर्थं तत्र सम्यक् इति एतदेव अहं चिन्तयति language barrier different language different things right सत्यम् अतः तद्वयमपि जस्टु सन्धिः मुख्यमस्ति व्यञ्जनसन्धि मध्ये भगिनी तदापि तद् अपि तदापि सम्यक् नास्ति तदापि सम्यक् अस्ति तत् अपि सम्यक् अस्ति द्वयमपि सम्यक् अस्ति अस्माकं विवक्षा अनुसारेण वक्तुं शक्नुमः तदापि भिन्नं तदापि भिन्नं तदपि तदापि तदापि भिन्नं पदं तत्र सन्धि नास्ति तथा वदति वा तदा वदति वा तदा अपि तदापि तद् स्वरसन्धिः तत् अपि तत् अपि तदपि इति आगच्छति सत्यं तथा अपि इत्युक्ते तत्र सवर्णदीर्घसन्धिः तत् अपि तदपि मोहन महोदय अहम् अनुष्टुप् पकार शब्दः एव पठितवान् अनुष्टुप् भवति इदानीं अनुष्टुप् इति एव जस्टु सन्धि तद् अनुष्टुप् तः अनन्तरम् अन्य अनुष्टुप् छन्दः इति आगच्छति खलु छ इति द्वितीयमस्ति खलु तद् चप्तसन्धि मध्ये इदानीम् अग्रे विद्याभगिनी पाठयिष्यति सा वदति अनुष्टुप् छन्दः इति वदामः चेत् प मध्ये परिवर्तनं भवति परन्तु तत्र ब एव तत्र अधुना बा मध्ये अपि परिवर्तनं कर्तुं शक्नुमः अस्तु इदानीं भगवद्गीतां कृत्वा तदनन्तरं शीघ्रं गच्छामः कोऽपि पठितुम् इच्छति मधु भगिनी पठति वा आं भगिनि केशव महोदय पठतु अञ्चलं हि मनः कृष्णः प्रमाथि बलवद् दृढम् अञ्चलं हि मनः कृष्णं प्रमाथि बलवद् दृढम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् इति भगवद्गीता मध्ये अस्ति बलवदृढम् अत्र बलवत् दृढम् इति अस्तु अग्रे अनन्तरं कः पठितुम् इच्छति मोहन महोदय पठति वा
न चैतद्विद्मः कतरन्नो ग्रियो यदा जयेम यदि वा नो जयोयुः यानेव हत्वा न जिजीविषा मस्तेव स्थिताः मुमुखे धार्तराष्ट्रा धृतराष्ट्राः। अस्तु, इदानीं चैत चैत द्विद्मः एतद्विद्मः। सत्यं तद् स्वरसन्धिः। इदानीं वयं व्यञ्जनसन्धिः वदामः चेत् अत्र व्यञ्जनसन्धिः अपि अस्ति। किं? चैदद् विद्मः, चैदद् विद्मः, तर्हि चैतत् विद्मः इति। एतत्तु स्वरसन्धिः मध्ये विसर्गसन्धिः, अनन्तरं चैतत् वृद्धिसन्धिः, विसर्गसन्धिः इति वदामि, वृद्धिसन्धिः, अनन्तरं तत्र चैदत् विद्मः, चैदद् विद्मः जस्वसन्धिः। अग्रे अग्रे डॉकिन् महोदय पठति वा? अत तेन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वार्ष्णेय बलात् इव नियोजितः। बलात् इव, सम्यक् एव उक्तवान्, बलात् इव, बलादिव, बलादिव नियोजितः, बलाद् इव, बलात् इव। अस्तु, भवन्तः श्लोके कुत्रापि यदा तदा पश्यन्ति स्वयमेव पश्यन्तु कुत्र कुत्र। इदानीं किम् इति कन्साल्टेशन् रूपेण पश्यामः। 1 2 3 4 तृतीयमध्ये परिवर्तनं भवति स्वरः अथवा व्यञ्जनम् अपि। क्षम्यतां, मृदुव्यञ्जने वाक् ईशः वागीशः मृदुव्यञ्जनं भवति चेत् तत्र किम् अत्र उदाहरणं न, केचित् भीताः केचित् भीताः इति। अनन्तरं षड् मध्ये परिवर्तनं षड् आननः षडानः द्विष् भयं द्विड् भयम् इति दृष्टवन्तः। एतदपि पदान्ते विद्यमानस्य 1 2 3 4 वर्णानां स्वरे परे व्यञ्जने मृदुव्यञ्जने परे वा अस्ति चेत् तत्र तृतीयव्यञ्जनं मध्ये परिवर्तनं भवति। मृदुव्यञ्जने परे तु अपादान्तानामपि भवति, अपदान्तानामपि भवति इति पदम् इति नामपदं क्रियापदम् अस्ति खलु, तत्र पदस्य अन्ते यत् अस्ति तद् अपदान्ते अपि मृदुव्यञ्जने अस्ति चेत् अपदान्ते अपि एतत् सम्भवति इति। शकारस्य स्वरे मृदुव्यञ्जने परे डकारादेशः भवति। अस्तु, तथा यत्र यत्र पदान्ते 1 2 3 4 वर्णः दृश्यते तत्र जस्त्वसन्धिः निश्चयेन करणीयः एव, तत्र तदा अन्य किमपि नास्ति। एतस्मात् परमेव अन्य चत्वारादि चत्वसन्धि तदा अनन्तरसन्धयः भवितुम् अर्हन्ति। प्रथमसोपानम् अस्ति जस्त्वसन्धिं करणीयम्। अस्तु, इदानीम् अहं स्थगयामि। विद्या भगिनी, श्रूयते वा? आम् आम् दृश्यते ननु? आम् आम् दृश्यते। जस्त्वसन्धीनां नियमाः के इत्यस्मिन् विषये एकैकं नियमं वक्तुं शक्नोति वा? हेमन्त् महोदय।
प्रथमः नियमः कः? भगिनी प्रश्नः अस्ति। जस्त्वसन्धि विषये प्रथमः नियमः कः इति। अथवा कोऽपि नियमः कमपि सेम् एस् द जत्स्वसन्धि। न, जस्त्वसन्धि विषये एव मम प्रश्नः। इदानीमेव अधीतं खलु अस्माभिः। न, एतत् न महोदय, जस्त्वसन्धि विषये। पदान्ते विद्यमानानां प्रथम द्वितीय तृतीय चतुर्थवर्णानां स्वरे परे तद्वर्गीय तृतीय व्यञ्जनम् आदेशः भवति। अपदान्ते तु मृदुव्यञ्जने परे तु अपदान्तानामपि तृतीयव्यञ्जनस्य आदेशः भवति इति प्रथमः नियमः। अनन्तरं द्वितीयः नियमः अस्ति षकारस्य स्वरे मृदुव्यञ्जने वा परे डकारादेशः भवति इति द्वितीयनियमः। अस्तु, इदानीं चत्वसन्धिविषये पश्यामः। अनन्तरं यत्र यत्र पदान्ते प्रथम द्वितीय तृतीय चतुर्थ वर्णः दृश्यते तत्र तत्र जस्त्वसन्धिः निश्चयेन करणीयः। अस्तु, एतस्मात् परमेव चर्त्वादिसन्धयः। इदानीम् अग्रे वयं चर्त्वसन्धिविषये पठामः खलु। अतः चर्त्वसन्धेः करणात् पूर्वं जस्त्वसन्धिः करणीयः इति स्मरामः। अस्तु, प्रथमं जस्त्वसन्धिं कुर्मः, तदनन्तरमेव चर्त्वसन्धिं कुर्मः। चर्त्वसन्धिः कु वर्गः खलु, कच ठ थ प इति कु वर्गः अस्ति। प्रथमः वर्गः कथमः वर्गः? प्रथमः वर्गः इति प्रथमः वर्णः इति वक्तुं शक्नुमः खलु। इदानीं चर्त्वसन्धिविषये पठामः वयम्। उदाहरणानि पश्यामः। मोहन महोदय पठति वा? रामायणम् अनुष्टुप् छन्दसा रचितम् अस्ति। अनुष्टुप् जस्त्वसन्धिः प्रथमः जस्त्वसन्धि अनुष्टुप् चर्त्वम् अनुष्टुप्। Oh, there you go. अनुष्टुप् छन्दसा। उत्तमं महोदय, इदानीं भवतः प्रश्नस्य उत्तरं प्राप्तं खलु। अनुष्टुप् इति प्रातिपदिकं भवति। ततः वयं जस्त्वसन्धिं कृत्वा अनुष्टुप् इति प्राप्नुमः। तदनन्तरं चर्त्वसन्धिं यदा वयं कुर्मः तदानीम् अनुष्टुप् छन्दसा इति तादृशं भवति। अस्तु, जेम्स् महोदय द्वितीयं। जेम्स् महोदय पठति वा द्वितीयं वाक्यम्? अस्मत् पत्रं भवता प्राप्तं ननु। अस्मद् पत्रम् अस्मत् पत्रम् इति चतुः। अस्मद् इति अत्र जस्त्वं कृतं खलु। यदा वयं कुर्मः जस्त्वसन्धिं कुर्मः तदानीमपि पुनः किं भवति? तृतीयवर्णः समानदकारः भवति खलु। अस्मद् इत्येव भवति। तदनन्तरं यदा चर्त्वं कुर्मः अस्मत् पत्रम् इति भवति। इदानीं बालमहोदय। सर्वे सत्कीर्तिः सम्पादनीया। सर्वैः सत्कीर्तिः सम्पादनीया। तकार सत् कीर्तिः तवर्गस्य। सो प्रथमवर्ण त एव सद् कीर्तिः भविष्यति। मध्य तृतीय तकार पुनः प्रथमवर्ण तकार सत्कीर्तिः। प्रथम द्वितीय तृतीय चतुर्थ वर्णानां स्थाने
जश् आदेशः भवति खलु तृतीयव्यञ्जनस्य आदेशः भवति जस्त्वसन्धिं कुर्मः तदनन्तरं चर्त्वसन्धिं भूत्वा सत् कीर्तिः इति भवति हेमन्त महोदय अधेमात्रा षट् खाद्यानि कृतानि सो षट् जस्त्वं षट् अस्ति षड् इति प्रातिपदिकतः प्रथमं षड् जस्त्वसन्धिः भवति तदनन्तरं षट् खाद्यानि इति चर्त्वं भूत्वा प्राप्नुमः कार्तिक महोदय कोऽपि विपत्कालं न इच्छति विपद् कालम् उत्तमं विपद् विपद् इति विपद्तः जस्त्वसन्धिः दकारः एव अतः तृतीयव्यञ्जनम् एव भवति अतः समानं भवति इत्यतः तदनन्तरं चर्त्वं कुर्मः विपत्कालम् इति चर्त्वं कृत्वा विपत्कालम् इति प्राप्नुमः दिवाकर महोदय परिषत् कार्यं मया कृतं परिषद् परिषद् कार्यं जस्त्वम् अपि समानं भवति तदनन्तरं चर्त्वं यदा कुर्मः परिषत् कार्यम् इति भवति अस्तु अनुष्ठुब् भगिनी तत्र तु जषत्वं च मृदुव्यञ्जने अस्ति चेत् पूर्वपदं नास्ति तत्र तु कर्कशव्यञ्जने अस्ति किमर्थं जषत्वं इदा पूर्वं पठितं खलु महोदय एतत् प्रथमं चिन्तयन्तु एतत् तु पदान्ते इति चिन्तयन्तु अस्तु खलु प्रथमं यदा वयम् एतत् प्राप्नुमः इदानीं सन्धिं कृत्वा अत्र सूचितम् अस्ति अस्तु सन्धिकरणात् पूर्वं किम् आसीत् प्रक्रिया का इति पश्यामः चेत् प्रथमम् अनुष्टुब् इत्येव आसीत् अग्रे किं पदम् अस्ति कः वर्णः अस्ति इति किमपि वयं न जानीमः अस्तु अतः प्रथमम् अनुष्टुब् इति अस्ति इति कृत्वा वयं जस्त्वं कुर्मः सन्धिकार्यं भवति जस्त्वं तु मृदुव्यञ्जने स्वरा एव अस्ति स्वरे परे अथवा मृदुव्यञ्जने परे अनन्तरम् इतोपि एकमस्ति वाक् अत्र पृथक् अस्ति चेदपि अवसाने इति अस्माभिः अधीतं खलु अन्ते अस्ति अपदान्ते न महोदय इतोपि एकम् इदानीं दर्शयामि अहं कुत्र अस्ति क्षम्यतां चिन्ता मास्तु महोदय इदानीम् अत्र पश्यतु अस्तु अत्र पश्यतु कवर्गः वाग् भवति लिट् इत्यस्य लिड् भवति तत् इत्यस्य तद् भवति अनुष्टुब् इत्यस्य अनुष्टुब् भवति संहिता नास्ति चेदपि संहिता तत्र अवसाने भवति तत्र अवसाने भवति अस्तु अवसाने भवति इत्यतः प्रथमं जस्त्वसन्धिं कुर्मः संहिता नास्ति चेदपि जस्त्वसन्धिः भवति अस्तु तदनुगुणं प्रथमम् अत्र जस्त्वसन्धिः कृतम् अस्तु धन्यवादः तदनन्तरं चर्त्वसन्धिं कुर्मः अग्रे किम् अस्ति इति दृष्ट्वा अग्रे कः वर्णः अस्ति कर्कशव्यञ्जनम् अस्ति इति कृत्वा इदानीं चर्त्वसन्धिं कुर्मः इति तात्पर्यम् अस्तु नियमानां विषये उदाहरणानि दृष्टवन्तः वयं भवन्तः इदानीमेव जानन्ति कथम् इति बहु सरलम् अस्ति कर्कशव्यञ्जन सन्धिविषये चर्त्वसन्धिविषये भवन्तः एव इदानीं उदाहरणं दृष्ट्वा एव अवगतवन्तः इति दृश्यते पश्यामः कः नियमः कर्कशव्यञ्जने परे प्रथम द्वितीय तृतीय चतुर्थ वर्णानां तत्तत् वर्गीय
प्रथमवर्णः आदेशः भवति। तद्वर्गीय प्रथमवर्णः आदेशः भवति। अस्तु, प्रथम द्वितीय तृतीय चतुर्थवर्णानां कर्कषव्यञ्जने परे, कर्कषव्यञ्जने इत्युक्ते ख चट थप ख छ ठ त थ प श ष स इति सर्वे वर्णाः अन्तर्भूताः भवन्ति खलु कर्कषव्यञ्जनेषु। आदेशः कः भवति? प्रथमः प्रथमः वर्णः आदेशः भवति। इदानीं माहेश्वरसूत्राणि मध्ये आगच्छति खलु। भवन्तः इदानीं जश् वर्णः इति दृष्टवन्तः जस्त्वसन्धिविषये खलु। प्रत्याहारः कः आसीत्? जबगडदश्। जश् प्रत्याहारः इत्युक्ते जबगडदश् इति आसीत्। इदानीं चर्त्वसन्धिविषये चर् भवति। चर् प्रत्याहारः भवति। चर् प्रत्याहारः कः इति वक्तुं शक्नुवन्ति वा? माहेश्वरसूत्राणि कोऽपि वक्तुं शक्नोति वा? हयवरट् लण् ञमङणनं झभै गडदश् जबगडदश् कपचटतचटतौ शशसर्। अत्र चर् वर्णाः एव अत्र भवन्ति खलु। अतः चर्त्वसन्धिः इति नाम। अस्तु, परन्तु एतस्मिन् चर्त्वसन्धौ प्रथमवर्णः एव आदेशः भवति। वर्गप्रथमः एव आदेशः भवति, न तु अत्र श श स इति। श श स इति कुत्र आदेशः आसीत्? कस्मिन् सन्धौ आदेशः आसीत् इति स्मरति वा? गते चक्रे अस्माभिः अधीतम्। शकार विसर्गसन्धिमध्ये उत्तमं महोदय। सकारसन्धौ विसर्गसन्धौ सकारसन्धौ श श स इत्यपि आदेशः आसीत् पूर्वम्। अस्तु, परन्तु अत्र चर्त्वसन्धौ तस्य आदेशः न भवति, केवलं वर्गप्रथमवर्णस्य आदेशः एव भवति इत्यपि स्मरामः। अस्तु, उदाहरणं पश्यामः। दिक् अधिकं फालः दिग्फालः। अत्र प्रथमं जस्त्वं कृतं खलु। दिक् इत्यस्य दिग् अवसाने अस्ति इति कृत्वा जस्त्वं कृतं प्रथमं। तदनन्तरम् इदानीं तृतीयव्यञ्जनम् अस्ति। प्रथम द्वितीय तृतीय व्यञ्जनानां कर्कषव्यञ्जने परे पकारः अस्ति। कर्कषव्यञ्जने परे भवति प्रथमवर्णः आदेशः भवति। अस्तु, गकारस्य ककारः भवति। गकारस्य ककारः आदेशः भवति। अस्तु, अतः ग इत्यस्य स्थाने ख आदेशः। दिक्पालः इति अस्माभिः प्राप्तम्। चर्त्वसन्धिः कृतम्। इतोपि एकम् उदाहरणं पश्यामः। सम्पद् कुमार अधिकः कुमारः। सम्पद् योगः कुमारः। अत्र कः वर्णः अस्ति? अवसाने कः वर्णः अस्ति? दकारः अस्ति। एषः तृतीयवर्णः। जस्त्वम् अपि समानमेव भवति खलु। यदा जस्त्वं कुर्मः समानतृतीयवर्णः एव भवति। अतः सम्पद् योगः कुमारः इत्येव भवति। इदानीं प्रथम द्वितीय तृतीय चतुर्थवर्णानां परे कर्कषव्यञ्जनमस्ति चेत् कः आदेशः भवति? तृतीयव्यञ्जनस्य स्थाने
तानि वर्गस्य प्रथमवर्णः आदेशः भवति। अतः दकारस्य स्थाने तकारः वर्गीयप्रथमवर्णः चटक न भवति खलु। तद्वर्गीयप्रथमवर्णः आदेशः भवति। सम्पत् कुमारः दकारस्य स्थाने तकारः आदेशः। सम्पत् कुमारः। इदानीम् अभ्यासं कुर्मः। प्रयत्नं कुर्वन्तु। दिवाकरमहोदय प्रयत्नं करोति वा? उत् पतति जश्वसन्धिः तृतीय उद् उत्तमं महोदय। पतति उद् चर्त्वसन्धिः उत् प्रथमस्थाने उत् पतति इति भवति। उत्तमं महोदय। अतः तकारस्य स्थाने प्रथमं जस्त्वं कृत्वा दकारादेशः भवति। तदनन्तरं अग्रे पतति इति अस्ति। पकारः प्रथमस्तम्भवर्णः खलु। अतः कः आदेशः भवति? प्रथमः वर्णः आदेशः भवति। अतः पुनः तकारः भवति। उत्पतति। अस्तु, एतदेव सोपानम्। अतः प्रक्रियां दर्शयित्वा एव वयं कुर्मः सर्वदा। अस्तु, रोहित महोदय प्रयत्नं करोति वा? जस्त्वसन्धिन षड् खाद्यानि अनन्तरं चर्त्वसन्धिना षट् खाद्यानि। उत्तमं महोदय। षकारः कुत्र भवति इति भवन्तः अधीतवन्तः खलु। तत्र एव भवति। अतः अत्र षष् इत्यस्य दकारः भवति। तदनन्तरं दकारस्य स्थाने टकारादेशः भवति। अग्रे ख अस्ति, कर्कषव्यञ्जनम् अस्ति इति कृत्वा दकारस्य स्थाने पुनः प्रथमवर्णः आदेशः भवति। मोहन महोदय प्रयत्नं करोति वा? म्यूट् मध्ये अस्ति भवान्। क्षम्यतां। यावत् कर्म यावत् प्रथमं जस्त्वसन्धि यावत् इद् इक् इत् ता ख यावत् कर्म प्रथमं जस्त्वसन्धिं कृत्वा यावद् इति भवति। तदनन्तरं पुनः तृतीयव्यञ्जनं प्रथम द्वितीय तृतीय चतुर्थ व्यञ्जनानां कर्कषव्यञ्जने परे प्रथमवर्णः आदेशः भवति इत्यतः पुनः यावत् कर्म इति भवति। केशव महोदय, श्रीराम महोदय प्रयत्नं कर्तुं शक्नोति वा? वेदान्त महोदय वेदान्त महोदय प्रथमं करोतु। अनुष्टुप् छन्दः अनुष्टुप् छन्दः प्रथमं तृतीयव्यञ्जनस्य आदेशः खलु। बकारस्य स्थाने तृतीयव्यञ्जनं भवति। तदनन्तरं तृतीयव्यञ्जनस्य स्थाने प्रथमः वर्णः, तृतीयवर्णः प्रथमं, तदनन्तरं प्रथमः वर्णः आदेशः भवति। अग्रे कर्कषव्यञ्जनम् अस्ति इति कृत्वा। श्रीराम महोदय। कुक्कुत् ककुद् कुक्कुत् ककुत् तदनन्तरं ककुत्स्थः ककुद् एव भवति। किमर्थं? तृतीयव्यञ्जनस्य स्थाने अवसाने अस्ति चेत् पुनः यदा जस्त्वं कुर्मः तृतीयव्यञ्जनम् एव भवति। ककुद् समानं भवति। तदनन्तरं अग्रे
ककुत् कर्कषव्यञ्जनमस्ति इत्यतः ककुत्तः प्रथमः वर्णः आदेशः भवति। ककुत्स्थः ककुत्स्थः। उत्तमं महोदय। केशव महोदय प्रयत्नं करोति वा? केशव महोदय अस्ति वा? बालमहोदय प्रयत्नं करोति वा? षष् पदं षकारस्य स्थाने डकार आगच्छति। षड् पदं अनन्तरं डकारस्य प्रथम टकार अस्ति। षट् पदम्। उत्तमं महोदय। षट् पदम् इति प्राप्तम् इदानीम्। उत्तमं। सरलं खलु? इदानीं जस्त्वसन्धेः अभ्यासः अपि अभवत्, चर्त्वसन्धेः अभ्यासः अपि अभवत् खलु? नियमः कः इति पुनरेकवारं पुनस्मरणं कुर्मः। कर्कषव्यञ्जने परे कर्कषव्यञ्जनानि कानि? प्रथम द्वितीय स्तम्भवर्णाः श ष स इति कर्कषव्यञ्जनानि। कर्कषव्यञ्जने परे प्रथम द्वितीय तृतीय चतुर्थ वर्णानां तत्तत् वर्गीय प्रथमः वर्णः आदेशः भवति। अस्तु? एकवारं एकं पत्रं स्वीकृत्य लिखन्तु। सर्वेषां सन्धीनां विषये मया अपि लिखितं एतादृशं व्यञ्जनसन्धिः, जस्त्वसन्धिः इत्युक्ते कः नियमः, कुत्र कुत्र जस्त्वसन्धिः भवति, तदनन्तरं चर्त्वसन्धिः इदानीम् अधीतं। चर्त्वसन्धौ कः नियमः? पूर्ववर्णः कः, परवर्णः कः? पूर्ववर्णः कः भवितुमर्हति, परवर्णः कः भवितुमर्हति? आदेशः कः? कस्य स्थाने आदेशः? पूर्ववर्णस्य स्थाने आदेशः। लिखन्ति चेत् पुनस्मरणार्थं बहु उपयोगाय भवति। अस्तु? आदेशः इत्युक्ते कः अर्थः इति भवन्तः जानन्ति खलु? नूतनपदस्य आगमनं भवति। नूतनपदम् आगच्छति, आगमनम् अस्ति, नूतनपदम् आगच्छति, नूतनवर्ण। इदानीं तु अत्र आदेशः इत्युक्ते शत्रुवत् आदेशः इति वदामः खलु? शत्रुवत् आदेशः इत्युक्ते पूर्वं यः वर्णः आसीत् तस्मिन् स्थाने तत् सः वर्णः अपि अत्र भवति वा न, सः वर्णः निर्गच्छति, तस्य स्थाने अन्यस्य वर्णस्य आदेशः भवति इत्यतः आदेशः इति वदामः। अस्तु? आगमः अपि भवति, परन्तु अन्यस्मिन् सन्धौ भवति, न जस्त्वसन्धौ अथवा चर्त्वसन्धौ। अष्टाध्यायी मध्ये अवसाने वर्गीय तृतीय व्यञ्जनस्य तद्वर्गीय प्रथमव्यञ्जनं विकल्पेन आदेशः भवति। जस्त्वसन्धि प्रकरणे वाग् इति आसीत् खलु? चर्त्वसन्धि वाक् इति भवति। जस्त्वसन्धौ अवसाने नित्यं भवति खलु? तादृशम् अवसाने वयं कुर्मः इति आसीत्, परन्तु इदानीं किम् अस्ति? अवसाने वर्गीय तृतीय व्यञ्जनस्य तद्वर्गीय प्रथमव्यञ्जनं विकल्पेन आदेशः भवति। अतः वाक् इत्यपि लिखामः, वाग् इत्यपि, द्वयमपि सम्यक् भवति, वाक् अथवा वाग्। अस्तु? मरुद् इत्यस्य मरुत् इति विकल्पेन भवति। अज् इत्यस्य अच् इति विकल्पेन भवति। अनुष्टुप् इत्यस्य अनुष्टुप् इति विकल्पेन भवति। सम्राड् जस्त्वसन्धिप्रकरणे, चर्त्वसन्धिप्रकरणे सम्राट्। षड् इति जस्त्वसन्धिप्रकरणे भवति, षट् इति चर्त्वसन्धिप्रकरणे भवति। लिड् जस्त्वसन्धिः, लिट्
इति चर्त्वसन्धिः। अस्तु, इदानीम् अष्टाध्यायी मध्ये पश्यन्ति चेत् भवन्तः जानन्ति अत्र किमर्थं वाग् वाक् द्वयमपि लिखितमस्ति। अस्तु, मरुत् मरुद् इति लिखितमस्ति, चरित् चरिद् लिखितमस्ति इति इदानीं वयं ज्ञातवन्तः। अस्तु, किमर्थमित्युक्ते अत्र अवसाने वर्गीय तृतीयव्यञ्जनस्य तत्तत् वर्गीय प्रथमव्यञ्जनं विकल्पेन आदेशः भवति इत्यतः द्वयमपि प्रयोगे भवति। रूपद्वयमपि साधु इति अवगच्छामः। अस्तु, तावदेव वयं शान्तिमन्त्रम् उक्त्वा विरमामः। सर्वे भगिनी अग्रिम स्लैड् अपि प्रदर्शयतु भगिनी एकवारं। परन्तु अग्रिम पुनस्मरणार्थं एव भवन्तः परन्तु एतादृशं पुनस्मरणम् एतत् भवन्तः तद् लिखित्वा स्थापयन्ति चेत् भवतां कृते लाभाय। अस्तु, इतोपि अधिकानि उदाहरणानि प्रयत्नं कुर्वन्ति चेत् बहु लाभाय भवति। अत्र एतस्मिन् सन्धिपुस्तकम् इति अस्ति, भवन्तः प्रायः जानन्ति इति मन्ये। सन्धिपुस्तके इतोपि अधिकानि उदाहरणानि सन्ति। अनन्तरं गीताप्रवेशपुस्तके अपि अधिकानि उदाहरणानि सन्ति। अनन्तरं यदा वयं साहित्यं पठामः, भाषाप्रवेशपुस्तके अपि, परन्तु गीताप्रवेशपुस्तके निश्चयेन अस्ति। भाषाप्रवेश नास्ति क्षम्यतां नास्ति। अनन्तरं यदा वयं साहित्यं पठामः, इदानीम् अस्माभिः दृष्टं खलु भगवद्गीतातः उदाहरणानि अस्माभिः दृष्टं खलु, उदाहरणानि दृष्टानि। तादृशं यदा भगवद्गीतां पठन्ति अथवा अन्य साहित्यानि पठन्ति तदानीमपि भवन्तः अत्र कः सन्धिः भवितुमर्हति, अत्र कः सन्धिः भवितुमर्हति इति चिन्तयित्वा कुर्वन्ति चेत् बहु लाभाय भवति। अतः अद्य एव किमपि साहित्यं स्वीकृत्य पठन्तु, कः सन्धिः अस्ति। इतः पूर्वम् अस्माभिः स्वरसन्धिः अधीतः खलु, तदनन्तरं विसर्गसन्धिः अधीतः द्वितीयस्तरे। इदानीं व्यञ्जनसन्धौ जस्त्वसन्धिः अनन्तरं चर्त्वसन्धिः अधीतः। अतः एतौ सन्धौ एकः सन्धिः आगच्छति वा इति चिन्तयित्वा पठन्ति चेत् बहु उपयोगाय भवति। एतदेव उत्तमः अभ्यासः इति वक्तुं शक्नुमः। अस्तु, कृपया प्रयत्नं कुर्वन्तु। शान्तिमन्त्रं उक्त्वा विरमामः। अस्तु, अत्र नास्ति इति मन्ये, शान्तिमन्त्रं न लिखितमस्ति, कोऽपि वक्तुं शक्नोति? रोहित् महोदय शान्तिमन्त्रं वदति वा? म्यूट् मध्ये अस्ति भवान्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शान्तिः। धन्यवादः। धन्यवादः सर्वेभ्यः।